प्रभुर्भीमप्रवरो वरदो वरः। स्थिरस्थाणुप्रभुर्भीमप्रवरो वरदो वरः। सर्वात्मा सर्वविख्यातः सर्वः सर्वकरो भवः। जटी चर्मी शिखण्डी च सर्वाङ्गः सर्वभावनः। हरश्च हरिणाक्षश्च सर्वभूतहरप्रभुः। प्रवृत्तिश्च निवृत्तिश्च नियतः शाश्वतो ध्रुवः। श्मशानवासी भगवान् खचरो गोचरोर्दनः। अभिवाद्यो महाकर्मा तपस्वी भूतभावनः। उन्मत्तवेषप्रच्छन्नः सर्वलोकप्रजापतिः। महारूपो महाकायो वृषरूपो महायशाः। महात्मा सर्वभूतात्मा विश्वरूपो महाहनुः। लोकपालोऽन्तर्हितात्मा प्रसादो नीललोहितः। पवित्रं च महांश्चैव नियमो नियमाश्रितः। सर्वकर्मा स्वयंभूत आदिरादिकरो निधिः। सहस्राक्षो विशालाक्षः सोमो नक्षत्रसाधकः। चन्द्रः सूर्यस्य निकेतुर्ग्रहो ग्रहपतिर्वरः। आद्यन्तलयकर्ता च मृगबाणार्पणो नघः। महातपा घोरतपा अदीनो दीनसाधकः। संवत्सरकरो मन्त्रः प्रमाणं परमं तपः। योगी योज्यो महाबीजो महारेता महाबलः। सुवर्णरेताः सर्वज्ञः सुबीजो बीजवाहनः। दशबाहुस्त्वनिमिषो नीलकण्ठ उमापतिः। विश्वरूपः स्वयं श्रेष्ठो बलवीरो बलो गणः। गणकर्ता गणपतिर्दिग्वासाः काम एव च। मन्त्रवित्परमो मन्त्रः सर्वभावकरो हरः। कमण्डलुधरो धन्वी बाणहस्तः कपालवान्। अशनिश्चतघ्नी खड्गी पट्टसी चायुधी महान्। स्रुवहस्तः सुरूपश्च तेजस्तेजस्करो निधिः। उष्णीषी च सुवक्त्रश्च उदग्रो विनतस्तथा। दीर्घश्च हरिकेशश्च सुतीर्थकृष्ण एव च। शृगालरूपः सिद्धार्थो मृडः सर्वशुभङ्करः। अजश्च बहुरूपश्च गङ्गाधारी कपर्जपी। ऊर्ध्वरेता ऊर्ध्वलिङ्ग ऊर्ध्वशायी नभस्थलः। त्रिजटश्चीरवासाश्च रुद्रसेनापतिर्विभुः। नक्तञ्चरोहश्चरश्च तिग्ममन्युः सुवर्चसः। गजः दैत्यहो कालो लोकधाता गुणाकरः। सिंहशार्दूलरूपश्च व्याघ्रचर्माम्बरावृतः। कालयोगी महानाथः सर्पकामश्चतुष्पथः। निशाचरः प्रेतचारी भूतचारी महेश्वरः। बहुभूतो बहुधरः स्वर्भानुरमितो गतिः। नृत्यप्रियो नित्यनर्तो नर्तकः सर्वलालसः। महाघोरो तपाशूरो नित्यो नीहो निरालयः। सहस्रहस्तो विजयो व्यवसायो ह्यतन्द्रितः। अमर्षणो मर्षणात्मा यज्ञः कामनाशकः। दक्षयागापहारी च सुसहो मध्यमस्तथा। तेजोपहारी बलः मुदितोऽर्धोजितो वरः। गम्भीरघोषो गम्भीरो गम्भीरबलवाहनः। न्यग्रोधरूपो न्यग्रोधो वृक्षकर्णस्थितिर्विभुः। सुतीक्ष्णदशनश्चैव महाकायो महाननः। विश्वक्सेनो हरिर्यज्ञः संयुगापीडवाहनः। तीक्ष्णतापश्च हर्यस्व सहायः कर्मकालवित्। विष्णुप्रसादितो यज्ञः समुद्रो बडवामुखः। हुताशनसहायश्च प्रशान्तात्मा हुताशनः। उग्रतेजा महातेजा जन्यो विजयकालवित्। ज्योतिषामयनं सिद्धिः सर्वविग्रह एव च। शिखी मुण्डी जटी ज्वाली मूर्तिजो मूर्धगो बली। वैष्णवः प्रणवीताळी खेली कालत्रिकण्टकः। नक्षत्रविग्रहमतिर्गुणबुद्धिर्लयोगमः। प्रजापतिर्विश्वबाहुर्विभागः सर्वतोमुखः। विमोचनः सुसरणो हिरण्यकवचोद्भवः। मेघजो बलचारी च महीचारी स्तुतस्तथा। सर्वतूर्यविनोदी च सर्ववाद्यपरिग्रहः। व्याळरूपो गुहावासी ग्रहमाली तरङ्गवित्। त्रिदशकालदृक्सर्वकर्मबन्धविमोचनः। बन्धनस्त्वसुरेन्द्राणां युधि शत्रुविनाशनः। साङ्ख्यप्रसादो दुर्वासाः सर्वसाधुनिषेवितः। प्रस्कन्दनो विभागज्ञो ह्यतुल्यो यज्ञभागवित्। सर्ववासः सर्वचारी दुर्वासा वासवोमरः। हैमो हेमकरो यज्ञः सर्वधारी धरोत्तमः। लोहिताक्षो महाक्षश्च विजयाक्षो विशारदः। सङ्ग्रहो निग्रहकर्ता सर्पचीरनिवासनः। मुख्यो मुख्यश्च देहश्च काहलिः सर्वकामदः। सर्वकालप्रसादश्च सुबलो बलरूपभृत्। सर्वकामप्रदश्चैव सर्वदः सर्वतोमुखः। आकाशनिर्विरूपश्च निपातो ह्यवशखगः। रौद्ररूपोऽंशुरादित्यो बहुरश्मिः सुवर्चसी। वसुवेगो महावेगो मनोवेगो निशाचरः। सर्ववासी श्रियावासी उपदेशकरोकरः। मुनिरात्मा निरालोकः सम्भग्नश्च सहस्रदः। प्लक्षी च प्लक्षरूपश्च अतिदीप्तो विशाम्पतिः। उन्मादो मदनः कामो ह्यश्वत्थोऽर्थकरो यशः। वामदेवश्च वामश्च प्राग्दक्षिण उदङ्मुखः। सिद्धयोगी महर्षिश्च सिद्धार्थः सिद्धसाधकः। भिक्षुश्च भिक्षुरूपश्च विपणो मृदुरव्ययः। महासेनो विशाखश्च षष्टिभागो गवाम्पतिः। वज्रहस्तश्च विश्रम्भो चमूस्तम्भन एव च। वृत्तावृत्तकरस्तालो मधुर्मधुकलोचनः। वाचस्पत्यो वाजसनो नित्यमाश्रितपूजितः। ब्रह्मचारी लोकचारी सर्वचारी विचारवित्। ईशान ईश्वरः कालो निशाचारी पिनाकभृत्। निमित्तस्थो निमित्तं च नन्दिर्नान्दीकरो हरिः। नन्दीश्वरश्च नन्दी च नन्दनो नन्दिवर्धनः। भगहारी निहन्ता च कालो ब्रह्मा पितामहः। चतुर्मुखो महालिङ्गश्चारुलिङ्गस्तथैव च। लिङ्गाध्यक्षः सुराध्यक्षो योगाध्यक्षो युगावहः। बीजाध्यक्षो बीजकर्ता अध्यात्मानुगतो बलः। इतिहासः सकल्पश्च गौतमोध निशाकरः। दम्भो ह्यदम्भो वैदम्भो वश्यो वशकरः कलिः। लोककर्ता पशुपतिर्महाकर्ता ह्यनौषधः। अक्षरं परमं ब्रह्म बलवान् शक्त एव च। नीतिर्ह्यनीतिः शुद्धात्मा शुद्धो मान्यो गतागतः। बहुप्रसादः सुस्वप्नो दर्पणो धत्वमित्रजित्। वेदकारो मन्त्रकारो विद्वान् समरमर्दनः। महामेघनिवासी च महाघोरो वशीकरः। अग्निज्वालो महाज्वालो ह्यतिधूम्रो हुतो हविः। वृषभः शङ्करो नित्यं वर्चस्वी धूमकेतनः। नीलस्तधाङ्गलुब्धश्च शोभनो निरवग्रहः। स्वस्तिदस्वस्तिभावश्च भागी भागकरो लघुः। उत्सङ्गश्च महाङ्गश्च महागर्भपरायणः। कृष्णवर्णः सुवर्णश्च इन्द्रियं सर्वदेहिनां। महापादो महाहस्तो महाकायो महायशाः। महामूर्धा महामात्रो महानेत्रो निशालयः। महान्तको महाकर्णो महोष्टश्च महाहनुः। महानासो महाकम्बुर्महाग्रीवश्मशानभाक्। महावक्षा महोरस्को ह्यन्तरात्मा मृगालयः। लम्बनो लम्बितोष्टश्च महामायः पयोनिधिः। महादन्तो महादंष्ट्रो महाजिह्वो महामुखः। महानखो महारोमा महाकेशो महाजटः। प्रसन्नश्च प्रसादश्च प्रत्ययो गिरिसाधनः। स्नेहनो स्नेहनश्चैव अजिरश्च महामुनिः। वृक्षाकारो वृक्षकेतुरनलो वायुवाहनः। गण्डली मेरुधामा च देवाधिपतिरेव च। अथर्वशीर्षः सामास्यऋक्सहस्रामिते क्षणः। यजुःपादभुजो गुह्यप्रकाशो जङ्गमस्तथा। अमोघार्धप्रसादश्च अभिगम्यः सुदर्शनः। उपकारप्रियः सर्पः कनकः काञ्चनच्छविः। नाभिर्नन्दिकरो भावः पुष्करस्तपति स्थिरः। द्वादशस्त्रासनश्चाद्यो यज्ञो यज्ञसमाहितः। नक्तं कलिश्च कालश्च मकरः कालपूजितः। सगणो गणकारश्च भूतवाहनसारथिः। भस्माशयो भस्मगोप्ता भस्मभूतस्तरुर्गुणः। लोकपालस्तथा लोको महात्मा सर्वपूजितः। शुक्लस्त्रिशुक्लसम्पन्नः शुचिर्भूतनिषेवितः। आश्रमस्थक्रियावस्थो विश्वकर्ममतिर्वरः। विशालशाखस्ताम्रोष्ठो ह्यम्बुजालः सुनिश्चलः। कपिलः कपिशः शुक्ल आयुश्चैव परोपरः। गन्धर्व्यो ह्यदतिस्तार्क्ष्य सुविज्ञेयः सुशारदः। परश्वधायुधो देवो ह्यनुकारी सुबान्धवः। तुम्बवीणो महाक्रोध ऊर्ध्वरेता जलेशयः। उग्रो वंशकरो वंशो वंशनादो ह्यनिन्दितः। सर्वाङ्गरूपो मायावी सुहृदोऽन्यनिलो नलः। बन्धनो बन्धकर्ता च सुबन्धनविमोचनः। स यज्ञारिः स कामारिर्महादंष्ट्रो महायुधः। बहुधा निन्दितः सर्वः शङ्करश्चन्द्रशेखरः। अमरेशो महादेवो विश्वदेवः सुरारिः। अहिर्बुध्न्यो नीलाभश्च चेकितानो हरिस्तथा। अजैकपाश्च कापाली त्रिशङ्कुरजितः शिवः। धन्वन्तरिर्धूमकेतुस्कन्दो वैश्रवणस्तथा। धाता शक्रश्च विष्णुश्च मित्रस्त्वष्टा ध्रुवोधरः। प्रभावः सर्वगो वायुरर्यमाः सविता रविः। उषुङ्गुश्च विधाता च मान्धाता भूतभावनः। विभुर्वर्णविभावी च सर्वकामगुणावहः। पद्मनाभो महागर्भश्चन्द्रवक्त्रो नीलो नलः। बलवांश्चोपशान्तश्च पुराणः पुण्यचञ्चुरी। कुरुकर्ता कुरुवासी कुरुभूतो गुणौषधः। सर्वाशयो गर्भचारी सर्वेषां प्राणिनां पतिः। देवदेवः सुखासक्तः सदसत्सर्वरत्नवित्। कैलासगिरिवासी च हिमवद्गिरिसंश्रयः। कूलहारी कूलकर्ता बहुविद्यो बहुप्रदः। वणिजो वर्धकी वृक्षो वकुलश्चन्दनच्छदः। सारग्रीवो महाशत्रुरलोलश्च महौषधः। सिद्धार्थकारी सिद्धार्थश्चन्दो व्याकरणोत्तरः। गान्धारश्च सुवासश्च तपःसक्तो रतिर्नरः। महागीतो महानृत्यो ह्यप्सरो गणसेवितः। महाकेतुर्महाधातुर्नैकसानुचरश्छलः। आवेदनीय आवेशः सर्वगन्धसुखावहः। तोरणस्तारणो वातः परिधीपतिखेचरः। संयोगो वर्धनो वृद्धो ह्यतिवृद्धो गुणाधिकः। नित्य आत्मा सहायश्च देवासुरपतिः पतिः। युक्तश्च युक्तबाहुश्च देवो दिवि सुपर्वणः। आषाढश्च शुषाढश्च ध्रुवोध हरिणो हरः। वपुरावर्तमानेभ्यो वसुश्रेष्ठो महापथः। गान्धारश्च सुवासश्च तपःसक्तो रतिर्नरः। महागीतो महानृत्यो ह्यप्सरो गणसेवितः। महाकेतुर्महाधातुर्नैकसानुचरश्छलः। आवेदनीय आवेशः सर्वगन्धसुखावहः। तोरणस्तारणो वातः परिधीपतिखेचरः। संयोगो वर्धनो वृद्धो ह्यतिवृद्धो गुणाधिकः। नित्य आत्मा सहायश्च देवासुरपतिः पतिः। युक्तश्च युक्तबाहुश्च देवो दिवि सुपर्वणः। आषाढश्च शुषाढश्च ध्रुवोध हरिणो हरः। वपुरावर्तमानेभ्यो वसुश्रेष्ठो महापथः। शिरोहारी विमर्शश्च सर्वलक्षणलक्षितः। अक्षश्च रथयोगी च सर्वयोगी महाबलः। समाम्नायो समाम्नायस्तीर्थदेवो महारथः। निर्जीवो जीवनो मन्त्रः सुभाक्षो बहुकर्कशः। रत्नप्रभूतो रक्ताङ्गो महार्णवनिपानवित्। मूलं विशालो ह्यमृतो व्यक्ताव्यक्तस्तपोनिधिः। आरोहणोऽधिरोहश्च शीलधारी महायशाः। सेनाकल्पो महाकल्पो योगो योगकरो हरिः। युगरूपो महारूपो महानागहनोवधः। न्यायनिर्वहणः पादः पण्डितः ह्यचलोपमः। बहुमालो महामालः शशीहरसुलोचनः। विस्तारो लवणकूपस्त्रियुगः सफलोदयः। त्रिनेत्रश्चो विषण्णाङ्गो मणिविद्धो जटाधरः। बिन्दुर्विसर्गः सुमुखः शरः सर्वायुधः सहः। निवेदनः सुखाजातः सुगन्धारो महाधनुः। गन्धपाली च भगवानुत्थानः सर्वकर्मणां। मन्थानो बहुलो वायुः सकलः सर्वलोचनः। तलस्तालः करस्ताली ऊर्ध्वसंहननो महान्। छत्रं सुच्छत्रो विख्यातो लोकः सर्वाश्रयक्रमः। मुण्डो विरूपो विकृतो दण्डी कुण्डी विकुर्वणः। हर्यक्षककुभो वज्री शतजिह्वः सहस्रपात्। सहस्रमूर्धा देवेन्द्रः सर्वदेवमयो गुरुः। सहस्रबाहुः सर्वाङ्गश्चरण्यः सर्वलोककृत्। पवित्रं त्रिककुन्मन्त्रः कनिष्ठः कृष्णपिङ्गलः। ब्रह्मदण्डविनिर्माता शतघ्नीपाशशक्तिमान्। पद्मगर्भो महागर्भो ब्रह्मगर्भो जलोद्भवः। गभस्तिर्ब्रह्मकृद्ब्रह्मा ब्रह्मविद्ब्राह्मणो गतिः। अनन्तरूपश्चैकात्मा तिग्मतेजः स्वयंभुवः। ऊर्ध्वगात्मा पशुपतिर्वातरंहा मनोजवः। चन्दनी पद्मनालाभश्चुरभ्युत्तरणो नरः। कर्णिकारमहास्रग्वी नीलमौलिः पिनाकभृत्। उमापतिरुमाकान्तो जाह्नवी भृगुमाधवः। वरो वराहो वरदो वरेण्यः सुमहास्वनः। महाप्रसादो दमनः शत्रुहा श्वेतपिङ्गलः। प्रीतात्मा परमात्मा च प्रयतात्मा प्रधानधृत्। सर्वपार्श्वमुखस्त्र्यक्षो धर्मसाधारणो वरः। चराचरात्मा सूक्ष्मात्मा अमृतो गोवृषेश्वरः। साध्यर्षिर्वसुरादित्यो विवस्वान् सवितामृतः। व्यासः सर्गः सुसंक्षेपो विस्तरः पर्ययो नरः। ऋतुः संवत्सरो मासः पक्षः संख्या समापनः। कलाकाष्ठालवा मात्रा मुहूर्ताः क्षपाक्षणाः। विश्वक्षेत्रं प्रजाबीजं लिङ्गमाद्यः सुनिर्गमः। सदसद्व्यक्तमव्यक्तं पिता माता पितामहः। स्वर्गद्वारं प्रजाद्वारं मोक्षद्वारं त्रिविष्टपं। निर्वाणं ह्लादनं चैव ब्रह्मलोकपरागतिः। देवासुरविनिर्माता देवासुरपरायणः। देवासुरगुरुर्देवो देवासुरनमस्कृतः। देवासुरमहामात्रो देवासुरगणाश्रयः। देवासुरगणाध्यक्षो देवासुरगणाग्रणीः। देवादिदेवो देवर्षिर्देवासुरवरप्रदः। देवासुरेश्वरो विश्वो देवासुरमहेश्वरः। सर्वदेवमयो चिन्त्यो देवतात्मात्मसम्भवः। उत्पत्तिविक्रमो वैद्यो विरजो नीरजोमरः। ईड्यो हस्तीश्वरो व्याघ्रो देवसिंहो नरर्षभः। विबुधो गवरः सूक्ष्मः सर्वदेवस्तपोमयः। सुयुक्तः शोभनो वज्री पापानां प्रभवो व्ययः। गुहकान्तो निजः सर्गः पवित्रं सर्वपावनः। शृङ्गी शृङ्गप्रियो बभ्रूराजराजो निरामयः। अभिरामः सुरगणो विरामः सर्वसाधनः। ललाटाक्षो विश्वदेवो हरिणो ब्रह्मवर्चसः। स्थावराणां पतिश्चैव नियमेन्द्रियवर्धनः। सिद्धार्थसिद्धभूतार्थ अचिन्त्यः सत्यव्रतः शुचिः। व्रताधिपः परं ब्रह्म भक्तानुग्रहकारकः। विमुक्तो मुक्ततेजाश्च श्रीमान् श्रीवर्धनो जगत्। फलश्रुति। यथा प्रधानं भगवानिति भक्त्या स्तुतो मया। यं न ब्रह्मादयो देवा विद्युस्तत्त्वेन नर्षयः। स्तोतव्यमर्च्यं वन्द्यं च कस्तोषति जगत्पतिं। भक्त्या त्वेवं पुरस्कृत्य मया यज्ञपतिर्विभुः। ततोऽभ्यनुज्ञानं सम्प्राप्य स्तुतो मतिमतां वरः। शिवमेभिस्तुवन् देवं नामभिः पुष्टिवर्धनैः। नित्ययुक्तः शुचिर्भूतः प्राप्नोत्यात्मानमात्मना। एतद्धि परमं ब्रह्म परं ब्रह्मादिगच्छति। ऋषयश्चैव देवाश्च स्तुवन्त्येतेन तत्पराः। स्तूयमानो महादेवस्तूयते नियतात्मभिः। भक्तानुकम्पी भगवान् आत्मसंस्थाकरो विभुः। तथैव च मनुष्येषु ये मनुष्याः प्रधानतः। आस्तिकाः श्रद्धदानश्च बहुभिर्जन्मभिस्तवैः। भक्त्या हनन्यमीशानां परं देवं सनातनम्। कर्मणा मनसा वाचा भावेनामिततेजसः। शयना जाग्रमाणाश्च व्रजन्नुपविशंस्तथा। उन्मिषन्निमिषंश्चैव चिन्तयन्तः पुनः पुनः। शृण्वन्तः श्रावयन्तश्च कथयन्तश्च ते भवम्। स्तुवन्तस्तूयमानाश्च तुष्यन्ति च रमन्ति च। जन्मकोटिसहस्रेषु नानासंसारयोनिषु। जन्तोर्विगतपापस्य भवे भक्तिः प्रजायते। उत्पन्ना च भवे भक्तिरनन्याः सर्वभावतः। भाविनः कारणं चास्य सर्वमुक्तस्य सर्वदा। एतद्देवेषु दुष्प्रापं मनुष्येषु न लभ्यते। निर्विघ्ना निर्मला रुद्रे भक्तिरव्यभिचारिणी। तस्यैव च प्रसादेन भक्तिरुत्पद्यते नृणाम्। येन यान्ति परां सिद्धिं तद्भावगतचेतसः। ये सर्वभावानुगता प्रपद्यन्ते महेश्वरम्। प्रपन्नवत्सलो देवः संसारार्तान् समुद्धरेत्। एवमन्येन कुर्वन्ति देवः संसारमोचनम्। मनुष्याणामृते देवं नान्याशक्तिस्तपो बलम् इति देवेन्द्रकल्पेन भगवान् सदसत्पतिः। कृत्तिवासास्तुतः कृष्णतण्डिना शुभबुद्धिना। स्तवमेतं भगवतो ब्रह्मा स्वयमधारयत्। गीयते च स बुध्येत ब्रह्मशङ्करसन्निधौ। इदं पुण्यं पवित्रं च सर्वदा पापनाशनम्। योगदं मोक्षदं चैव स्वर्गदं तोषदं तथा। एवमेतत् पठन्ते य एव भक्त्या तु शङ्करे। या गतिः साङ्ख्ययोगानां व्रजन्ते तां गतिं तथा। स्थवमेनं प्रयत्नेन सदा रुद्रस्य सन्निधौ। अब्दमेकं चरेद्भक्तः प्राप्नुयादीप्सितं फलम्। एतद्रहस्यं परमं ब्रह्मणो हृदि संस्थितम्। ब्रह्मा प्रोवाच शक्राय शक्रः प्रोवाच मृत्यवे। मृत्युः प्रोवाच रुद्रेभ्यो रुद्रेभ्यस्तण्डिमागमत्। महता तपसा प्राप्तं तण्डिना ब्रह्मसद्मनि। तण्डिः प्रोवाच शुक्राय गौतमाय च भार्गवः। वैवस्वताय मनवे गौतमः प्राह माधव। नारायणाय साध्याय मनुरिष्टाय धीमते। यमाय प्राह भगवान् साध्यो नारायणोच्युतः। नाचिकेताय भगवान् आह वैवस्वतो यमः। मार्कण्डेयाय वार्ष्णेय नाचिकेतोऽभ्यभाषत। मार्कण्डेयान्मया प्राप्तो नियमेन जनार्दन। तवाप्यहममित्रघ्नस्तवं दद्यां ह्यविश्रुतं। स्वर्ग्यमारोग्यमायुष्यं धन्यं वेदेन संवितं। नास्य विघ्नं विकुर्वन्ति दानवा यक्षराक्षसाः। पिशाचायातु धानां वा गुह्यका भुजगा अपि। यः पठेत शुचिर्भूत्वा ब्रह्मचारी जितेन्द्रियः। अभग्नयोगो वर्षन्तु सोऽश्वमेधफलं लभेत्। इति श्री शिवसहस्रनामस्तोत्रं सम्पूर्णम्।